अथ श्रीचिदम्बरसहस्रनामस्तवः। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणाम् निधये सर्वविद्यानां दक्षिणामूर्तये नमः। शङ्करं सच्चिदानन्दविग्रहं भक्तवत्सलम् चराचरगुरुं नित्यं वन्देऽहं श्रीचिदम्बरम्। अथ वक्ष्यामि शिवदं कलिकालमलापहम् चिदम्बरगुरोर्दिव्यं नाम्नां साहस्रमुत्तमम्। अस्य श्रीचिदम्बरदिव्यसहस्रनामस्तोत्रमन्त्रस्य श्रीदत्तात्रेयर्षये नमः शिरसि। अनुष्टुप्छन्दसे नमः मुखे। श्रीचिदम्बरेश्वरदेवतायै नमः हृदये। श्रीचिदम्बरप्रसादसिद्धिद्वारा ममाभीष्टसिद्ध्यर्थं जपे विनियोगः।